विज्ञानकलना। ॐ कल्या। ॐ विदक्ता। ॐ वैन्दवासिनी। ॐ तत्त्वादिका। ॐ तत्त्वमयी। तत्त्वमयी। ॐ तत्त्वमत्तस्वरूपिणी। ॐ सामगानप्रिया। ॐ सौम्या। ॐ सदाशिवकुटुम्बिनी। ॐ सव्यबसव्यमार्गस्था। ॐ सर्वापत् विनिवारिणी। ॐ स्वस्था। ॐ स्वाभवा मधुरा। ॐ धीरा। ॐ धीरसमर्चिता। ॐ चैतन्यार्घ्यसमाराध्या। ॐ चैतन्यकुसुमप्रिया। ॐ सदोदिता। ॐ सदा दुष्टा। ॐ करुणादित्यपाडला। ॐ दक्षिणाराध्या। ॐ दरस्मेरा मुखाम्बुजा। ॐ कौलिनी केवला। ॐ अनर्घ्यकैवल्यपददायिनी। ॐ सोस्त्रप्रिया। ॐ स्तुतिमती। ॐ श्रुतिसंस्कृतवैभवा। ॐ मनस्विनी। ॐ मानवती। ॐ मगेशी। ॐ मङ्गलाकृति। ॐ विश्वमात्रे। ॐ जगदात्तात्री। ॐ विशालाक्षी। ॐ विराहिणी। ॐ प्रकल्पा। ॐ परमोदारा। ॐ परमोमोदा। ॐ मनोन्मणि। ॐ व्यामकेशी। ॐ विमानस्था। ॐ वज्रिणी। ॐ वामकेशी। ॐ पञ्चयज्ञप्रिया। ॐ पञ्चप्रेतपञ्चादिशायिनी। ॐ पञ्चमी। ॐ पञ्चभूतेशी। ॐ पञ्चसंज्ञोपसारिणी। ॐ शाश्वती। ॐ शाश्वदैवर्या। ॐ सर्वदा। ॐ शम्भुमोहिनी। ॐ तरा। ॐ धरसुधा। ॐ धन्या। ॐ धर्मिणी। ॐ धर्मवर्धिनी। ॐ लोकातीता। ॐ गुणातीता। ॐ सर्वातीता। ॐ समात्मिका। ॐ बन्धुक कुसुमप्रिया। ॐ बाला। ॐ लीला विनोदिनी। ॐ सुमङ्गली सुखकरी। ॐ सुवेशाख्या। ॐ स्वासिनी। ॐ स्वासिनी अर्चन प्रीता। ॐ आशोभाना। ॐ सुत्तमानसा। ॐ बिन्दुदर्पणसन्तुष्टा। ॐ पूर्वजा। ॐ त्रिपुराम्बिका। ॐ दशमुद्रा समाराध्या। ॐ त्रिपुरा शिवशङ्करी। ॐ ज्ञानमुद्रा। ॐ ज्ञानकम्या। ॐ ज्ञेयस्वरूपिणी। ॐ योनिमुद्रा। ॐ त्रिकण्ठेशी। ॐ त्रिगुणाम्बा। ॐ अम्बा। ॐ त्रिकोणका। ॐ मनका। ॐ अद्भुताच्छारित्रा। ॐ वाञ्छितार्थप्रदायिनी। ॐ अभ्यास जातिसंज्ञाधा। ॐ षडद्वादितरूपिणी। ॐ अव्याजकरुणमूर्ते। ॐ अन्यावान्तदीपिका। ॐ आबालगोपविदिता। ॐ सर्वाणुङ्गालन्यशासना। ॐ श्रीचक्रराजनिलया। ॐ श्रीमत्त्रिपुरसुन्दरी। ॐ शिवा। ॐ शिवशक्त्यैक्यरूपिणी। ॐ ललिताम्बिकायै नमः। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरी नारायणि नमोऽस्तु ते। ॐ नमस्तेस्तु महामाये श्रीपीठसुरपूजिते शङ्खुचक्रगदाहस्ते श्रीमहालक्ष्मी नमोऽस्तु ते। ॐ ॐ ॐ. இத்துடன் ஸ்ரீ லலிதா சகஸ்ரநாம பாராயணம் முடிவுற்றது. நன்றி, வணக்கம்.